श्री शनि स्तोत्रम्। ओम अस्य श्री शनैश्वर स्तोत्रस्य दशरथ ऋषिः शनैश्वरो देवता त्रिष्टुप् छन्दः शनैश्वर प्रीत्यर्थं जपे विनियोगः। दशरथ उवाच कोणान्तकोरद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यां स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषौरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः शौरिः शनैश्वरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशधामानि प्रातरुत्थाय यः पठेत् शनैश्वरकृता पीडा न कदाचित् भविष्यति। श्रीनवग्रहकवचम्। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथ्यष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदा अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां
रोगे रोगात्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः श्रीदशमहाविद्या कवचम् ॐ अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक् छन्दः श्री महाविद्या देवता सर्वसिद्धि प्राप्त्यर्थे पाठे विनियोगः ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु यां यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौवेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा नलनभीषिणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहुमहाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्य कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घूरूपरि रक्षतु गुदं मुस्कां च मेढ्रं च नाभिं च सुरसुन्दरी पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिति मज्जादीन् पातु देवी सवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी कोणान्तकोरद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषौरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा
पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशधामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीनवग्रह कवचम् ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां वेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथ्यष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदा अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्रीदशमहाविद्या कवचम् ॐ अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक् छन्दः श्री महाविद्या देवता
सर्वसिद्धि प्राप्त्यर्थे पाठे विनियोगः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी। आग्नेयां षोडशी पातु यां यां धूमावती स्वयं। नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी। वायव्यां सततं पातु छिन्नमस्ता महेश्वरी। कौवेर्यां पातु मे देवी श्रीविद्याबगलामुखी। ऐशान्यां पातु मे नित्यां महात्रिपुरसुन्दरी। ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी। सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं। ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं। शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी। त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां। चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती। जिह्वां रक्षतु मे देवी जिह्वा नलनभीषिणा। वाग्देवी वदनं पातु वक्षः पातु महेश्वरी। बाहुमहाभुजा पातु कराङ्गुलिः सुरेश्वरी। पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी। उदरं पातु मे नित्यं महाविद्या महोदरी। उग्रतारा महादेवी जङ्घूरुपरिरक्षतु। गुदं मुस्कां च मेढ्रं च नाभिं च सुरसुन्दरी। पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी। रक्तमांसास्थिति मज्जादीन् पातु देवी सवासना। महाभयेषु घोरेषु महाभयनिवारिणी। पातु देवी महामाया कामाख्या पीठवासिनी। भस्माचलगता दिव्या सिंहासनकृताश्रया। पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा। रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी। कोणान्तकोरद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः। नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि। पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा। प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां। यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्।
गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरति पिनाकी एकस्त्रिधारिक यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशधामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीनवग्रह कवचम् ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादो केतुः सदा पातु वराह सर्वाङ्गमेव च तिथ्यष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगास्स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदा अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्रीदशमहाविद्या कवचम् ॐ अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक् छन्दः श्री महाविद्या देवता सर्वसिद्धि प्राप्त्यर्थे पाठे विनियोगः। ॐ प्राच्यां रक्षतु मे तारा कामरूप निवासिनी आग्नेयां षोडशी पातु यां यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौवेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यां महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी
त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वानलनभीषिणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहुमहाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्य कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घूरुपरिरक्षतु गुदं मुस्कां च मेढ्रं च नाभिं च सुरसुन्दरी पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिति मज्जादीन् पातु देवी सवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी कोणान्तकोरद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषौरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिर्यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशधामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीनवग्रह कवचम्
ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथ्यष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगास्स्थैर्यमेव च गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदा अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः श्रीदशमहाविद्या कवचम् ॐ अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक छन्दः श्री महाविद्या देवता सर्वसिद्धि प्राप्त्यर्थे पाठे विनियोगः ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु यां यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौवेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यां महात्रिपुरसुन्दरी ऊर्ध्वां रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा नलनभीषिणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहुमहाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घूरूपरि रक्षतु गुदं मुस्कां च मेढ्रं च नाभिं च सुरसुन्दरी पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिति मज्जादीन्
पातु देवी सवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी कोणान्तकोरद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषौरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिकयजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः एतानि दशधामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीनवग्रहकवचम् ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादो केतुः सदा पातु वराह सर्वाङ्गमेव च तिथ्यष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगास्स्थैर्यमेव च गुह्यां लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदा अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत्
अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्रीदशमहाविद्या कवचम्। ॐ अस्य श्री महाविद्या कवचस्य श्री सदाशिवऋषिः उष्णिक छन्दः श्री महाविद्या देवता सर्वसिद्धि प्राप्त्यर्थे पाठे विनियोगः। ॐ प्राच्यां रक्षतु मे तारा कामरूप निवासिनी आग्नेयां षोडशी पातु यां यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौवेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा नलनभीषिणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहुमहाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्या कट्यां देवी दिगंबरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घूरूपरि रक्षतु गुदं मुस्कां च मेढ्रं च नाभिं च सुरसुन्दरी पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिति मज्जादीन् पातु देवी सवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी कोणान्तकोरद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय
नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशधामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीनवग्रह कवचम् ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराह सर्वाङ्गमेव च तिथ्यष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगास्य स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदा अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः श्रीदशमहाविद्या कवचम् ॐ अस्य श्री महाविद्या कवचस्य
श्री सदाशिव ऋषिः उष्णिक्छन्दः श्री महाविद्या देवता सर्वसिद्धि प्राप्त्यर्थे पाठे विनियोगः। ओम प्राच्यां रक्षतु मे तारा कामरूप निवासिनी आग्नेयां षोडशी पातु यां यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौवेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यां महात्रिपुरसुन्दरी ऊर्ध्वां रक्षतु मे विद्या मातंगी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा नलनभीषिणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहु महाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्या कट्यां देवी दिगंबरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घूरुपरिरक्षतु गुदं मुस्कां च मेढ्रं च नाभिं च सुरसुन्दरी पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिति मज्जादीन् पातु देवी सवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी कोणान्तकोरद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषौरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय
अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी। एकस्त्रिधारिक यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। सन्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीनवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातु वराहः सर्वाङ्गमेव च तिथ्यष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगास्स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदा अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवाम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्रीदशमहाविद्या कवचम्। ॐ अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक् छन्दः श्री महाविद्या देवता सर्वसिद्धि प्राप्त्यर्थे पाठे विनियोगः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु यां यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौवेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यां महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या
सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा नलनभीषिणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहुमहाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्य कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घूरुपरिरक्षतु गुदं मुस्कां च मेढ्रं च नाभिं च सुरसुन्दरी पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थिति मज्जादीन् पातु देवी सवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी कोणान्तकोरद्रयमोधवभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरति च पीडां तस्मै नमः श्रीरविनन्दनाय सुरासुराः किं पुरुषौरगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्रा पशवो मृगेन्द्रा वन्यास्य ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय देशास्य दुर्गाणि वनानि यत्र सेनानिवेशापुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तिलैर्यवैर्मासगुणान्नदानैर्लोहेन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय अन्यत्प्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय सृष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिषु हरते पिनाकी एकस्त्रिधारिक यजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय सन्न्यष्टकं यः प्रयतः प्रभाते नित्यां सुपुत्रै पशुबान्धवैश्च पठेत्तु सौख्यं भुवभोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते कोणस्थः पिङ्गलो वभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन सस्तुतः एतानि 10 नामानि प्रातरुत्थाय यः पठेत्
शनैश्चरकृता पीडा न कदाचित् भविष्यति। श्रीनवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्ताण्डो कपालं रोहिणीपतिः मुखमङ्गारकः पातु कण्ठस्य शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदितिनन्दनः पादो केतुः सदा पातु वराह सर्वाङ्गमेव च तिथ्यष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंशो राशिः सदा पातु योगास्स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्रहा शुभप्रदा अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तु भक्त्या सह प्रियतः सुधीः सचिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमवाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगे रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारे नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्थेयं गुरुवङ्गनागमः सर्वपापे प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः। श्रीदशमहाविद्या कवचम्। ॐ अस्य श्री महाविद्या कवचस्य श्री सदाशिव ऋषिः उष्णिक् छन्दः श्री महाविद्या देवता सर्वसिद्धि प्राप्त्यर्थे पाठे विनियोगः। ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु यां यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौवेर्यां पातु मे देवी श्रीविद्याबगलामुखी ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुरा भ्रूयुगे पातु सर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवी जिह्वा नलनभीषिणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहुमहाभुजा पातु कराङ्गुलिः सुरेश्वरी पृष्ठतः पातु भीमास्य कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घूरुपरिरक्षतु गुदं मुस्कां च मेढ्रं च नाभिं च सुरसुन्दरी
पादाङ्गुलेः सदा पातु भवानी त्रिदशेश्वरी रक्तमांसास्थितिमज्जादीन् पातु देवी सवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माचलगता दिव्या सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीनं तु यस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी।